उच्यताम्। विद्यामाधवः इति सः सहस्रवर्षेभ्यः पूर्वम् आसीत्। तेन प्रायेण पञ्चमहाकाव्यानां व्याख्यानानि लिखितानि। तत्र कुमारसम्भवस्य एकं व्याख्यानं तेन लिखितं यत् मया प्राप्तं। कदा आसीत् एषः? सः प्रायेण द्वादशशतके आसीदिति वक्तुं शक्यं। कुत्र इति? सः उत्तरकन्नडमण्डले कर्णाटकराज्ये एव। तस्मिन् काले कर्णाटकराज्यम् इति आसीद्वा न वा मया न ज्ञायते। सः उत्तरकन्नडमण्डले, अधुना तस्य वंशीयाः सन्ति। ओ एवं? हा, होन्नावर इति पत्तनं तत्र अस्ति, गोकर्णसमीपे। स एव ग्रन्थान्ते लिखति अस्मिन् कुमारसम्भवव्याख्यानेन, किन्तु ज्योतिषशास्त्रे तेन माधवीयम् इति ग्रन्थः रचितः। तस्मिन् माधवीयाख्ये ग्रन्थे अन्ते स्वपरिचयं सः ददाति। तत्र गोकर्णात् दक्षिणस्याम् इति कश्चन श्लोकः वर्तते। अतः तस्मिन् प्रदेशे सः वसति स्म इति ज्ञायते। तस्य वंशीयाः अधुनापि सन्ति तत्र। तेन एवं व्याख्यानानि रचितानि इति बाल्ये मया श्रुतमासीत्, किन्तु नैव दृष्टमासीत्। अस्मिन् ज्योतिषग्रन्थे एव विद्यामाधवी पार्वतीरुक्मिणीयाख्यं द्विसन्धानकाव्यं लिखितम् इति तेनैव उल्लिख्यते, किन्तु तत् काव्यं कुत्रापि नैव दृष्टमासीत्। तत् काव्यम् अत्रैव बेङ्गलूरुनगरे प्रायेण वर्षद्वयात् प्राक् प्रकाशितम्, अस्माभिरेव प्रकाशितम्। कुत्र लब्धं तत् ग्रन्थः? सः ग्रन्थः केरळेषु आसीत्, एवमेव चेन्नैनगरे आसीत्। मया एका प्रतिरेव तत्र आश्रिता। अनन्तरं कन्नडजनानाम् उपयोगार्थं कन्नडभाषान्तरेण सह पार्वतीरुक्मिणीयाख्यं, तत् द्विसन्धानकाव्यं, तत् प्रकाशितं। केवलं कन्नडजनानाम् उपयोगार्थं कन्नडलिप्यामेव प्रकाशितं। द्विसन्धानम् इत्युक्ते किम् इति? द्विसन्धानम् इत्युक्ते एकस्य श्लोकस्य अर्थद्वयं भवति, एवमेव सम्पूर्णस्य काव्यस्य अर्थद्वयं भवति। कति पद्यानि सन्ति तस्मिन्? तत्र अष्टसप्तत्युत्तरद्विशतश्लोकाः सन्ति, नवसर्गात्मकं तत् काव्यं। तस्य काव्यस्य अर्थद्वयं, तस्मिन् काव्ये पार्वतीविवाहः यथा उक्तः वर्णितः, तद्वदेव रुक्मिणीविवाहोऽपि वर्णितः। एवं सम्पूर्णस्यापि काव्यस्य अर्थद्वयं भवति। प्रत्येकस्य श्लोकस्य अर्थद्वयं भवति इति नियमो नास्ति। तत्र द्वयोः विवाहयोः कथा वक्तव्या अस्ति एकेनैव प्रयत्नेन। तदानीं तत्र द्वयोः अपि यथा सम्बद्धं स्यात् पद्यं, तथा तत्र रचना क्रियते। किन्तु क्वचित् श्लेषमर्यादया अवश्यं अर्थः कर्तव्यो भवति। स्वारस्यमयमस्ति, हा अस्ति। एवं द्विसन्धानकाव्यं तत्। अनन्तरम् अन्येषां काव्यानां व्याख्यानं लिखितम् इति मया ज्ञातं खलु, तदपि मया द्रष्टव्यमिति चिन्तितम्। एवं क्वचित् कुमारसम्भवस्य व्याख्यानं प्राप्तमस्ति। इदं व्याख्यानमपि अत्यन्तं समीचीनमस्ति। तत्र पृष्ठाः सन्ति ग्रन्थे? ग्रन्थे गरि इति ताळपत्राणि सन्ति। ताळपत्राणि तत्र अष्टाविंशत्युत्तर एकशत पत्राणि सन्ति। तत्र कया लिप्या लिखितं? सा लिपिः तिकळारि इति उच्यते अस्माभिः। तिकळारिः लिखितं, हा। स्फुटमस्ति वा सर्वं? स्फुटमस्ति, सम्पूर्णमस्ति। हा, सम्पूर्णमस्ति। सम्पूर्णमित्युक्तौ कुमारसम्भवस्य अष्टमसर्गपर्यन्तमेव अस्ति। अष्टमसर्गः अपि तेन न व्याख्यायते। तत्र कारणं तत्र सम्भोगशृङ्गारः अस्ति इति कृत्वा तत् नैव व्याख्यातुम् उचितम् इति व्याख्यानम् अत्रैव विरम्यते इति तेन व्याख्याकारेण उच्यते। कथमस्ति व्याख्यानं? व्याख्यानं बहु समीचीनं, प्रौढतया वर्तते। तत्र अत्र व्याकरणविशेषाः उच्यन्ते, एवं सन्दर्भानुसारेण वेदान्तविचारः अपि उच्यते। हा, पञ्चवादिकायाः मङ्गलश्लोकः तत्र उल्लिखितः वर्तते।
तर्हि मल्लिनाथव्याख्यानस्य अपेक्षया एतद् इदं प्राचीनं भवति, प्राचीनमपि विस्तृतमपि वा? हा, विस्तृतं तथैव स्यात्। मल्लिनाथव्याख्यानं यावद् वर्तते तावदेव एतद् स्यात्। अन्यशास्त्राणां तत्र बहूनाम् उल्लेखः वर्तते, तत्र तत्र सन्दर्भानुसारेण यद्यदपेक्षितं तत् सर्वं लिख्यते। पुनः प्राचीनव्याख्यानखण्डनमपि क्रियते क्वचित्। ओहो, एवम् एवमस्ति। तर्हि तस्य प्राग् अन्यव्याख्यानानि आसन्नेव आसन्नेव। कालिदासस्य विषये किमपि लिखितो वा तत्र, ऐतिह्यविषयाः? महाकविकवीन्द्रेण इति लिखितं कालिदासस्य विषये, तावदेव, अन्यत् किमपि नैव लिखितम्। अस्तु, तत्र स्वात्मा स्वस्य विषये किमपि लिखितं वा? स्वस्य विषये तस्मिन् व्याख्याने नास्ति, तत्र किमपि नास्ति। तस्य ट्रान्स्क्रिप्शन् कर्तुं कियान् कालः इदानीं स्वीकृतः अस्ति? मया नैरन्तर्येण तदेव कार्यं न कृतम्, अतः बहुदिनानि व्यतीतानि।